तन्मे मनः शिवसङ्कल्पवतो शोकारादिरकमनुज्ञान्ये नीयते वीसुविपादिन इव इलप्रतिसञ्जतजिरञ्जविचं तन्मे मनः शिवसङ्कल्पवतो हरिः ॐ मा ॐ सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपादाः ततसाङ्गुलं पुरुष एवेदकुं सर्वञ्जर्भूतं च भाव्यं मा उदामृतपथेशानो एतावान् समयिमातो जाया च पूर्वः पादस्य कृत्वा भूतानि प्रपादस्यामृतं दिवि त्रिपादुके अविततो विराड जायत विराजो अधिमूलकः तजातो अध्यरिचत पश्चातो विमतो तस्मात् ज्ञातर्वन्तः संवृतं प्रकदाज्यं वा पशोस्ताजके बाह्यव्यानारण्या ग्राम्या च ये तस्मात् ज्ञातर्वन्तः च शामानि जनिरे छन्दाको